സ്തുതേ വിശാലബുദ്ധേ ഭുല്ലാരവിന്ദായതപത്രനേത്ര യേന ത്വയാ ഭാരതതൈലഭൂഃ പ്രജ്വാലിതോ ജ്ഞാനമയപ്രദീപഃ പ്രപന്നഃ പാരിജാതായ സ്തോത്രവേത്രൈകപാണയേ ജ്ഞാനമുദ്രായ കൃഷ്ണായ ഗീതാമൃതദുഹേ നമഃ. സർവോപനിഷദോ ഗാനം ദ്വന്ദ്വ പാർസസുധീർഭോക്ത ദുഗ്ധം ഗീതാമൃതം മഹത് വസുദേവസുതം ദേവം കംസചാണൂരമർദ്ദനം ദേവകീ പരമാനന്ദം കൃഷ്ണം വന്ദേ ജഗദ്ഗുരും. ഭീഷ്മദ്രോണതടാ ജയദ്രഥജല ശല്യഗ്രാഹമതി കൃപേണ മഹനി കർണേന ദുര്യോധനീ സോത്തീർണ ഖലു പാണ്ഡവൈരണനദി കൈവർത്തക കേശവ പാരാശര്യവചഃ സരോജമമലം ഗീതാർത്ഥഗന്ധോത്കടം നാനാഖ്യാനകേസരം ഹരികഥാ സംബോധനാബോധിതം ലോകേ സജ്ജന ഷട്പദൈരഹര പേദീയമാനം മുദാ ഭൂയാത് ഭാരത പങ്കജംസിന ശ്രേയസേ മൂകം കരോതി വാചാലം പങ്കും ലംഘനം न श्रूयते महोदय. विशदैः गायन्तीं सामगाः ध्यानावस्थिततद्गतेन मनसः पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगण देवाय तस्मै नमः. देवाय तस्मै नमः. ഓം നമോ ഭഗവതേ വാസുദേവായ ശ്രീകൃഷ്ണായ പരബ്രഹ്മണേ. शक्यते किल सम्यक्? विवेक महोदय, भवान् किमपि उक्तवान्? इदानीं श्रूयते. श्रूयते खलु? चतुष्टयं पठितवन्तः. इदानीं पञ्चम श्लोकं वयं पश्यामः. 17 अध्यायः, पञ्चमश्लोकः. अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः. श्लोकं पुनः पठामि. अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः. भवन्तः अपि श्लोकं पठित्वा पश्यन्तु. अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः. षष्ठ
षष्ठः श्लोकः अपि तेन सह पश्यामः। कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। पुनः श्लोकं पठामि। कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। पञ्चमः षष्ठः श्लोकः भवन्तः अपि एकवारं पठित्वा पश्यन्तु। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसा मां चैवान्तः शरीरस्थं यस्सुर निश्चयान्। पदच्छेदं कुर्मः। अशास्त्रविहितं घोरं तप्यन्ते ते तपः जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। अनन्तरम् अग्रिम श्लोकस्य कर्षयन्तः षकारमेव कर्षयन्त इति अत्र दोषपूर्णम् अभवत्। कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां च एव अन्तःशरीरस्थं तान् विद्धि आसुरनिश्चयान् तान् विद्धि आसुरनिश्चयान् तान् विद्यासुरनिश्चयान्। इदानीं वयं पदच्छेदं दृष्टवन्तः, श्लोकमपि वयं पठितुं शक्नुमः। पदार्थः अशास्त्रविहितं शास्त्रेण न कथितं शास्त्रोक्तं नास्ति इत्यर्थः। अशास्त्रविहितं शास्त्रेण न कथितं शास्त्रेण न उक्तमस्ति। घोरं भयंकर अस्ति। तप्यन्ते इत्युक्ते उष्णं करोति इति तप्यन्ते ये तपः यः तपः जनाः इत्येव अर्थः मनुष्याः दम्भाहङ्कारसंयुक्ताः दम्भः तथा अहङ्कारयुक्ताः कामरागबलान्विताः कामः आसक्तिः तथा शक्तिः एतत् सर्वं मिलित्वा कर्षयन्तः इत्युक्ते कष्टम् अनुभवन्तः एतत् सर्वं कुर्वन्ति इति कारणेन कष्टम् अनुभवन्तः शरीरस्थं शरीरे स्थितं भूतग्रामं शरीरस्य भूतसमूहः अचेतसः चेतनारहितं इत्युक्ते बुद्धिरहितं मां भगवन्तं च एव अन्तःशरीरस्थं शरीरस्य अन्तः वर्तमानं तान् विद्धि जानीहि आसुरनिश्चयान् असुरगुणयुक्ताः तदनुगुणं कर्म कुर्वन्ति इत्यर्थः।
पश्यतु, अशास्त्रविहितं घोरं तप्यन्ते ये तपो जना, कथं दम्भाहंकार संयुक्तम् शरीरस्थं भूतग्राममचेतसः मां चैवान्तश्शरीरस्थं तान् विद्यासुरनिश्चयान्। एतस्य अन्वयः द्रष्टव्यः। ये जनाः अशास्त्रविहितं घोरं तपः तप्यन्ते दम्भाहंकार संयुक्ताः कामरागबलान्विताः शरीरस्थं भूतग्रामं च अन्तः शरीरस्थं मामेव कर्षयन्तः तान् अचेतसः आसुरनिश्चयान् विद्धि इति तस्य अन्वयः। पुनः एकवारं पठामि। ये जनाः अशास्त्रविहितं घोरं तपः तप्यन्ते दम्भाहंकार संयुक्ताः कामरागबलान्विताः शरीरस्थं भूतग्रामं च अन्तःशरीरस्थं मामेव कर्षयन्तः तान् अचेतसः आसुरनिश्चयान् विद्धि इति तस्य अन्वयः। सामान्य अर्थः तात्पर्यं किं भवति? केचन जनाः कठिनं तपः आचरन्ति। एषः तपः तावत् शास्त्रेण विहितं न भवति। इदं तावत् परम्परा प्राप्तं भवति, किन्तु अहङ्कारेण संवृतं भवति। कामवासनया प्रेरिताः ते स्वशरीरं शरीरस्थभूतान् अन्तः विद्यमानं मां च पीडयन्ति। एते निश्चयेन असुरगुणयुक्ताः इति जानीहि। किं ज्ञातव्यम् इति वदन्ति? एते असुरगुणयुक्ताः इति वदन्ति। के? ते वस्तुतया कठिनं तपः आचरन्ति, किन्तु तपः शास्त्रेण विहितं न भवति। किन्तु ते कथं प्राप्तवन्तः? ते प्राप्तवन्तः स्युः। तत् सम्पूर्णतया अहङ्कारेण संवृतम्, अहङ्कारेण भवति। कामवासनया प्रेरिताः ते स्वशरीरे शरीरस्थभूतान् अन्त विद्यमानं मां च पीडयन्ति। एते निश्चयेन असुरगणयुक्ताः इति जानीहि इति वदति। तस्य शाङ्करभाष्ये भगवत्पादैः किमुच्यते इति पश्यामः। अशास्त्रविहितम् इत्युक्ते न शास्त्रविहितम्, अशास्त्रविहितम् घोरं पीडाकरं प्राणिनाम् आत्मनः च तपः तप्यन्ते निर्वर्तयन्ति ये जनाः ते च दम्भाहंकार संयुक्ताः। दम्भः च अहंकारः च दम्भाहंकारौ ताभ्यां संयुक्तः दम्भाहंकार संयुक्तः। कामरागबलान्विताः कामः च रागः च कामरागौ तत् कृतं बलं कामरागबलं तेन अन्विताः कामरागबलान्विताः। तत्र किं वदन्ति? ये जनाः शास्त्रविहितं नास्ति, किन्तु घोररूपेण अन्यजीविनाम् अनन्तरं स्वस्यापि पीडनं कुर्वन्ति। कथम्? उग्रतपसा निष्ठाकारणेन तादृश कार्येषु ये प्रवृत्ताः भवन्ति, दम्भम् अहङ्कारम् इत्यादि कारणेनैव ते तादृश प्रवृत्ताः भवन्ति।
अस्ति तद् ते स्वयमेव स्वस्य शरीरं पीडयन्तः भवन्ति। कथमस्ति इति अग्रिमश्लोके तद्वदति। स्वस्य आहारादिकार्येषु आचरणे सर्वत्र कथं स्वयं पीडयन्ति। श्लोकं षष्ठः श्लोकः किं भवति? कर्षयन्तः शरीरस्थं भूत सुरनिश्चयान् कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैतान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। पश्यतु, कर्षयन्तः इत्युक्ते कृषि कुर्वन्तः, कृशं कुर्वन्ति। किं कृशं कुर्वन्ति? शरीरस्थं भूतग्रामं करणसमुदायम् अचेतसः केन कारणेन? अविवेकिनः मां च एव तत्कर्म साक्षिभूतम् अन्तःशरीरस्थं नारायणं कर्षयन्तः मदनुशासन कारणमेव मत्कर्षणं तान् विद्धि। आसुरनिश्चयान् असुरो निश्चयो येषां ते आसुरनिश्चयाः तान् परिहरणार्थं विद्धि इति उपदेशः। अविवेकी जनाः किं कुर्वन्ति? यः अविवेकी अस्ति सः स्वशरीरस्थं भूतग्रामादिकम् इत्युक्ते करणसमुदायं सम्पूर्ण अवयवानि तस्य कर्म साक्षिरूपेण अन्तर्यामिरूपेण यः भगवान् नारायणः अस्ति तमपि ते पीडयन्ति। स्वस्य अनुशासनेन तस्य निराकरणेन ते सुरप्रवृत्ति इत्युक्ते दृढनिश्चयेन ते सुरिककार्याणि आसुरनिश्चयानि तस्य परिहारार्थं किं किम् इति तद् अवगच्छन्तु। तादृश कानि कार्याणि ते कुर्वन्ति इति अवगच्छन्तु इति वदति। तस्मात् एतद् उपदेशः अस्ति। अत्र शाङ्करभाष्ये अग्रे अपि विवरणं करोति। आहाराणां च रस्य स्निग्धादिवर्गत्रयरूपेण भिन्नानां यथाक्रमं सात्विक राजस तामस पुरुष प्रियत्व दर्शनम् इह क्रियते। रस्य स्निग्धादिषु आहार विशेषेषु आत्मनः प्रीत्यतिरेकेण लिंगेन सात्विकत्वं राजसत्वं तामसत्वं च बुद्धिया रजस्तमोलिंगानाम् आहाराणां परिवर्जनार्थं सत्वलिंगानां च उपादानार्थं तया यज्ञादीनाम् अपि सत्वादिगुणभेदेन त्रिविधत्व प्रतिपादनम् इह राजस तामसान् बुद्ध्वा कथं तु नाम परित्यजेत् सात्विकान् एव अनुतिष्ठेत् इति एवम् अर्थ आह। इत्युक्ते किं वदति? सत्वरजस्तमो गुणानुसृत गुणानां मनुष्याः रसपूर्ण स्नेह सदृश स्नेह इत्युक्ते तैल इत्यर्थः तत्र
ത്രിവിധം ആഹാരാൻ തേ न श्रूयते महोदय। रजस्तमो गुणानुसृत मनुष्याः रसपूर्ण इत्युक्ते स्नेहमयादि त्रिविध आहारान् तत्र प्रीतिकारणेन रसपूर्ण स्नेहमयादि विविध प्रकारेण भक्षण भोजनपदार्थानि तेषाम् इच्छानुसृतं स्वस्मिन्नेव सात्विकं राजसिकं तामसिकम् इत्यादि गुणानां सान्निध्यम् इत्युक्ते रजस्तमो गुणसम्बन्ध पदार्थानां स्वयं ते त्यागं कुर्वन्ति। सत्त्वगुणप्रधानं यदस्ति तद् स्वीकरणं करणीयमस्ति। तेन तादृशरीत्या एव रजस्तमो गुण संयुक्त पदार्थाः सन्ति खलु, आहारपदार्थाः, यज्ञानुष्ठान कार्याणि ते तिरस्करणं कुर्वन्ति। ते केवलं सत्त्वप्रधान कार्याणि एव करणीयानि। इत्युक्ते यज्ञादि कार्याणि ये कुर्वन्ति सत्त्वादि विशेष गुणास्पदं त्रिविधं तस्य आहारस्य त्रैविध्यं किं किं भवति, सत्त्वगुणाधिष्ठितं किं भवति, रजोगुणाधिष्ठितं किं भवति, तमोगुणाधिष्ठितं किं भवति इत्यादि पृथक् पृथक् स्वीकृत्य अत्र विवरणं करोति। तद् सप्तम श्लोके तादृशरीत्या तस्य विवरणमस्ति। वयमपि अग्रिम श्लोके तद् द्रष्टुं शक्नुमः। इत्युक्ते सप्तमः श्लोकः अस्माभिः द्रष्टव्यः अस्ति। अत्र पश्यन्तु भवन्तः, विस्तरस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानम् तेषां भेदमिमं शृणु। पश्यतु, त्रिविधं किं किं भवति इति तत्र विवरणं करोति। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपस्तदा दानं तेषां भेदमिमं शृणु। इत्युक्ते अत्र आहारादीनां विषये वदति। आहारः तु अपि, आहारस्त्वपि कथं पदच्छेदं कुर्मः, आहारः तु अपि सर्वस्य त्रिविधः, त्रिविधो इत्युक्ते त्रिविधः भवति प्रियः। किं किं? यज्ञस्तपस्तदा दानं, यज्ञः तपः तथा दानं तेषां भेदमिमं शृणु। ते कथं कथं भवन्ति इति अत्र अहं वदामि इति उक्त्वा तत्र वदति। इत्युक्ते एकैकविभागजनानां कृते त्रिविधप्रिय आहाराः भवन्ति। यज्ञं तपः, यज्ञः तपः दानं, तस्य भेदाः के इति अत्र वदन्ति। इत्युक्ते भाष्ये तस्य पदच्छेदः अस्माभिः दृष्टः।
इदानीं किमस्ति सर्वस्य गुणत्रयात्मकानां त्रिविधि त्रिप्रकारः त्रिविधा इत्युक्ते त्रिप्रकारकः भवति प्रियः किं यज्ञः तपः तथा दानं तेषां तेषां सर्वेषां भेदं भिन्नताम् इमम् इदं पृथक् पृथक् शृणोतु पृथक् पृथक् शृणु आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु कथं त्रिविधं भवति इति अत्र वदति एतस्य अन्वयः कः आहारः अपि सर्वस्य त्रिविधः प्रियः भवति तु तथा यज्ञः तपः दानं तेषाम् इमं भेदं शृणु त्रिविधं कथं कथं भवति इति वदति मनुष्याणां मानवानां भोजनमपि तेषां गुणस्य आधारेण विभिन्नं भवति पश्यतु सामान्य जीवनं प्रति तेषाम् आहार विषये अत्र विवरणं करोति तदनुसृतमेव तेषां प्रवृत्तिः भवति किं किं भवति तेषां पार्थक्यं कुत्र कुत्र भवति एवमेव तैः अनुष्ठीयमानं त्रीणि कार्याणि यज्ञः तपः तथा दानम् अपि गुणाधारेण भिन्नं भवति तेषां भेदं मत्तः इदानीं शृणु अहं त्रिविधं किं किं भवति इति इदानीं वदामि अग्रिम श्लोके तदेव वदन्नस्ति अष्टमः श्लोकः किमस्ति आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धना रस्या स्निग्धा स्थिरा हृदया सात्विकप्रिया सात्विक आहाराः अतः सात्विकगुणयुक्तानां कुत्र कुत्र प्रियं भवति कीदृश आहारे तेषाम् इच्छा भवति इति अत्र वदति आयुस्सत्त्वबलारोग्य आयुः बलम् आरोग्यम् आयुस्सत्त्वबलारोग्य सुखप्रीति स्निग्धा स्थिरा हृदया सात्विका प्रिया सात्विक जनानां सत्वगुणयुक्तानां कुत्र तेषाम् इच्छा भवति कीदृश आहारे भवति तस्य पदच्छेदः आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धना एकमेव पदमस्ति अनन्तरं रस्याः स्निग्धाः स्थिराः हृद्याः आहाराः सात्विकप्रियाः इति पदच्छेदः आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः किं किमस्ति तत्र आयुः सत्त्वं बलम् आरोग्यं सुखं प्रीति एतत् सर्वं वर्धयन्ति रस्याः किं तद् रसयुक्ताः स्निग्धाः स्नेहयुक्ताः स्थिराः स्थैर्ययुक्ताः हृदयाः मनसः अभिलषितम् आहाराः भोजनपदार्थाः सात्विकप्रियाः सत्त्वगुणयुक्तानां प्रियाः पश्यतु सत्त्वगुणयुक्तानां प्रिय आहारः कीदृशं भवति इति वदति किं किम् अस्ति तत्र आयुः ओजः बलम् आरोग्यं सुखं प्रीति एतस्य सर्वस्यापि वर्धनं करोति तत् कीदृशं भवति रसमयं भवति अनन्तरं स्नेहमयं भवति इत्युक्ते तैल स्वभावः भवति तस्य घृतम् इत्यादि दीर्घशेषिः भवति तस्य हृद्य आहारः भवति एतत् सर्वमेव सात्विकगुणयुक्तानां प्रिय आहाराः
अत्र अन्वयः आयुस्सत्त्वबलारोग्यसुखप्रीतिवर्धनम् रस्याः स्निग्धाः स्थिराः हृद्याः आहारः सात्विकप्रियाः स्पष्टतया उक्तम् सात्विकयुक्तानां सत्त्वगुणयुक्तानाम् आहाराः तत्र तेषां प्रीतिः कुत्र कुत्र भवति आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रिया तत् किं किं भवति इति वदति अत्र पश्यतु एतस्य तात्पर्यम् अस्ति सात्विक आहारं ये इच्छन्ति ते कीदृश आहारं स्वीकुर्वन्ति ये सत्त्वगुणयुक्ताः ते तादृशं तत्र शकारमस्ति तादृशम् आहारम् इच्छन्ति यत् आयुः वर्धयति सत्त्वगुणपोषकं भवति शक्तिः आनन्दः आरोग्यं तृप्तिः च अनेन आहारेण लभ्यते सत्त्वगुण आहार पदार्थाः तावत् रसयुक्ताः स्नेहगुणयुक्ताः स्थैर्यतावर्धकाः मनसः अभिलषितं च भवति अत्यन्त विशेषः इत्युक्ते मनसः तेषाम् अन्तरङ्गे तस्य आहारस्य उपरि एव इच्छा भवति तद् रसयुक्तं भवति तैल स्वभावेन भवति अनन्तरम् आयुः वर्धयति सत्त्वगुणपोषकं भवति शक्ति आनन्द आरोग्य तृप्ति इत्यादि तेन कारणेन भविष्यति इत्यर्थः किं किं भवति आयुः च सत्त्वं च बलम् आयुः सत्त्वं च बलं च आरोग्यं च सुखं च प्रीतिः च आयुस्सत्त्वबल आरोग्यसुखप्रीतयः तासां विवर्धनाः आयुस्सत्त्वबल आरोग्यसुखप्रीतिविवर्धनाः ते च रस्याः रसोपेताः स्निग्धा स्नेहवन्तः स्थिराः चिरकालस्थायिनो देहे हृद्याः हृदयप्रियाः आहाराः सात्विकप्रियाः सात्विकस्य इष्टाः यः सत्त्वगुणयुक्तः अस्ति तस्य इच्छा कीदृश आहारे भवति आयुः अनन्तरं मनसः दृढतां ददाति बलवर्धनम् आरोग्यवर्धनं सुखवर्धनं प्रीतिदायकं च भवति तद् कीदृशं भवति रसपूर्णं भवति तैलस्वभावेन भवति शरीरे तद् चिरकालं तिष्ठति मनसः हृद्यं च भवति तादृश आहारमेव कः इच्छति सात्विकप्रकृति यस्य अस्ति सः इच्छति इति स्पष्टतया तस्य आहारविषये कीदृश आहारं सः इच्छति इति अष्टमश्लोके भगवता उक्तम् इदानीम् एकमपि श्लोकं वयं द्रष्टुं शक्नुमः कट्वम्लवण अत्युष्णतीक्ष्णरूक्षाविदाहिन आहारराजसस्येष्ट दुःखशोकामयप्रदा इदानीं पश्यतु रजोगुणयुक्तानां सत्त्वगुणयुक्तानाम् आहारः कीदृशः भवति इति उक्तं तदनन्तरं रजोगुणयुक्तानां वदति कट्वम्लवणात्युष्णतीक्ष्णरूक्षेष्ट दुःखशोकामयप्रदा पश्यतु अस्माकं स्वभावानुसृतम् अस्माकम् आहारे अपि संतृप्तिः भवति अथवा इच्छा भवति अथवा आहार अनुसृतमेव अस्माकं स्वभावः अपि भवति इति अत्र स्पष्टतां करोति किं किं वदति
രജോ ഗുണയുക്ത ആഹാരസ്യ വൈശിഷ്ട്യം കിം? കടു, അമ്ലം, ലവണം, അതി ഉഷ്ണം, തീക്ഷ്ണം, രൂക്ഷം വിദാഹിനഃ ആഹാരാः രജസസ്യ ഇഷ്ടാः ദുഃഖശോകാമയപ്രദാः. യസ്യ രജോ ഗുണഃ അസ്തി തസ്യ ഇച്ഛാ കുത്ര കുത്ര ഭവതി? കട്വംളനത്യുഷ്ണതീഷ്ണരൂക്ഷവിദാഹിനഃ ഇത്യത്ര അതിശബ്ദഃ കട്വാദിക്ഷു സർവത്ര യോജ്യഃ ഇതി കടുഃ അത്യുഷ്ണഃ അതിതീക്ഷ്ണഃ ഇതി ഏവം. കടുശ്ച അമ്ലശ്ച ലവണശ്ച അത്യുഷ്ണശ്ച തീക്ഷ്ണശ്ച രൂക്ഷശ്ച വിദാഹീച തേ ആഹാരാः രാജസസ്യ ഇഷ്ടാः ദുഃഖശോകാമയപ്രദാः ദുഃഖം ച ശോകം ച ആമയം ച പ്രയച്ഛന്തി ഇതി ദുഃഖശോകാമയപ്രദാः. രജോ ഗുണയുക്താനാം കീദൃശാഹാരേ പ്രീതി ഭവതി ഇതി വദതി? കടു, കടു ഇത്യുക്തെ കടു एव, അമ്ലം, അമ്ലഗുണः, तिन्द्रिणी इत्यादि भवति किल, मरीचिका इत्यादि तस्य कटु भवति. तिन्द्रिणी इत्यादीनाम् अथवा जम्बीरस्य सर्वम् अम्लत्वं भवति. लवणं वयं जानीमः, लावण्यं तस्य लवणत्वं लवणस्यैव भवति. अति उष्णम् अतीव उष्णयुक्तम् अत्यधिकं तापयुक्तं, तीक्ष्णम् अतितीक्ष्ण भोजनं, रूक्षं शुष्कं भवति तद्, विदाहिनः मरीचिका बाहुल्यं तत्र भवति. आहाराः भोजनपदार्थाः रजसस्य राजसगुणयुक्तानाम् इष्टाः प्रियं दुःखशोकामयप्रदाः दुःखः शोकः रोगः उत्पादकाः. एतत् कथं भवति? रजोगुणयुक्तानां कीदृशाहारे इच्छा भवति तद् तेन कीदृश परिणामः भवति? दुःखं जनयति, शोकं जनयति, अनन्तरं रोगाः भवन्ति. एतस्य सर्वस्यापि उत्पादकाः भवन्ति एतादृश आहाराः. अन्वयः कट्वम्ललवणात्युष्णतीक्ष्णारूक्षविदाहिनः दुःखशोकामयप्रदाः रजसस्य च इष्टाः. रजसस्य इष्ट आहारः किं किं भवति? श्रेष्ठ तदेव रजोगुणयुक्तानाम् इष्टाहारः दुःखशोकामयप्रदाः. तत् किं किं करोति? दुःखं, शोकः, रोगः, एतत् सर्वं प्रदानं करोति. तत् आहारं कथं तस्य तद् रूपं प्राप्नोति, केन कारणेन तादृशम् आहारं भवति इति वदति. एतस्य तात्पर्यं किं? सत्त्वगुणयुक्तानाम् उक्तवन्तः, रजोगुणयुक्तानां पश्यतु 17 अध्यायः अस्माकं सर्वेषां जीवनेन सह बहु सम्बन्धः अस्ति तस्य. नित्यजीवने वयं कीदृश आहारं स्वीकुर्मः तदनुसृतम् अस्माकं स्वभावः भवति इति वदति. कुत्र अस्माकम् इच्छा भवति? कटु, आम्लं, लवणम्, अति उष्णं, तीक्ष्णं, शुष्कं तथा मरीचिका बाहुल्यम् एतादृशं भोजनं, षकारः न शकारः, रजोगुणयुक्तानां प्रियं भवति. एतादृशं भोजनं दुःखं, शोकं तथा रोगं च उत्पादयन्ति. रजोगुणयुक्त भोजनं वयं स्वीकुर्मः चेत् किं भवति? सत्त्वगुणयुक्त भोजनेन किं किं भवति? अनन्तरं अग्रे स्वाभाविकतया तमो गुणयुक्त भोजनेन किं किं भवति इति वदति. अद्य वयं दृष्टवन्तः
कुतः आरभ्य अद्य दृष्टवन्तः? सत्त्वगुणयुक्त आहाराः के? ततः आरभ्य वयम् अद्य पठितवन्तः। पञ्चमः, षष्ठः, सप्तमः, अष्टमः श्लोकाः। भवन्तः एकवारं पश्यन्तु। पञ्चश्लोकान् वयं दृष्टवन्तः। पुनः अपि एकवारं पठामः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामराकबलान्विताः शरीरस्थं तान् विद्यासुरनिश्चयान्। अनन्तरम् आहारस्त्वमपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रिया कट्वम्ललवणतीक्ष्णतीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः। इतोपि तामसिक आहारं कथं भवति इति वदति। तस्य कारणं वदति, कथं तस्य निर्माणं भवति, केन कारणेन आहारं तामसिकं भवितुम् अर्हता अस्ति। तत्तु वयम् अग्रिमसप्ताहे पश्यामः। कथं तद् भवति, बहु प्राक्टिकल् अस्ति। जीवने अस्माभिः एतद् द्रष्टुं शक्यते। यातयामं गतरसं पूतिपर्युषितं च यद् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। ये तमोगुणयुक्ताः भवन्ति ते कीदृश आहारम् इच्छन्ति इति वदति। तद् अग्रिमवर्गे वयं पश्यामः। अद्य वयमत्र समापयामः। इदानीं वयं सप्तम, अष्टम, नवम श्लोकान् वयं दृष्टवन्तः। अग्रिम दशमश्लोकः अग्रिमसप्ताहे पश्यामः। पश्यतु, भगवद्गीतायाः अन्तिमभागं प्रति यदा आगच्छति तदानीम् एकैकं कीदृश आहारस्य स्वीकरणं करणीयं, कीदृशभोजनं कीदृशस्वभाव उत्पादकं भवति, एकैकस्य अन्तरङ्गस्य नियन्त्रणं वयं कथं कर्तुं शक्नुमः, आहारादिकार्येषु कथम् अस्माभिः नियन्त्रणं करणीयम्, अस्माकं स्वाभाविकी इच्छा कुत्र भवति, तस्य परिवर्तनं वयं कथम् आनेतुं शक्नुमः इत्यादि जीवनेन अत्यन्तसम्बन्धितकार्याणि एव अग्रिमश्लोकेषु वदन्ति। तस्मात् वयं तद् अग्रिमसप्ताहे पश्यामः। सर्वे अपि एतान् श्लोकान् पठन्तु। न केवलं श्लोकान् पठन्तु, भवन्तः अपि एतद् प्राक्टिकल् जीवने अपि आनेतुं प्रयत्नं कुर्वन्तु। तदा एव तस्य जीवनस्य प्रयोजनं भवति। अत्र अद्य वयं समापयामः। सर्वेषां नमस्कारः, प्रणमामि। अग्रिमसप्ताहे मिलामः। धन्यवादः धन्यवादः महोदय। विवेक जी कुत्र अस्ति इदानीं?